जमा निकालि कऽ स्थापित करू। एगो छै ने, एगो चांदी वाला जे छै। लक्ष्मी हथिन चांदी वाला। आब थारीके पूरबसँ पूजा करू। थारिएके अन्दरमे करबै। हँ, ओहि पूरबमे करबै। एना कऽ घूमैत घूमैत आ पूजा करू। हँ, इएह थारीमे। आब खत्म आब फिर ओहो पाठ करू। ओम विष्णु इहा गच्छ यः तिष्ठ जल घंटी एतान् पाद्यात् अध्यात्मने स्नाने पुनर् आत्मन्यान् ॐ विष्णवे नमः धैर्यजलिदम् अर्घम् ॐ विष्णवे नमः धैर्यजलिदम् आत्मन्यम् ॐ विष्णवे नमः चानन्दलेपनम् ॐ विष्णवे नमः ज्योतिर्यते ज्योतिला ॐ विष्णवे नमः फूल्य एतानि पुष्पाणि ॐ विष्णवे नमः एतानि पुष्पाणि ॐ विष्णवे नमः फूल्य एतानि पुष्पाणि ॐ विष्णवे नमः सौन्दर्य नम ॐ विष्णवे नमः। एगो तुलसी पात में चानन भिड़ा हुआ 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 हल्का चंदन भिड़ा। इदम सचंदन तुलसी पत्रम ओम विष्णवे नमः। बिलपत्र ल लिया। इदम बिलपत्रम ओम विष्णवे नमः। जल घंटे एतानि पुष्प धूप तांबूल यथाभा नानादि नैवेद्यान् ओम विष्णवे नमः। फेर जल लिया। इदम आचमन्यम ओम विष्णवे नमः। दुनू हाथे फूल ल लिया। एक पुष्पांजलि ओम विष्णवे नमः। आब दक्षिण पूरब के कोन, दक्षिण ई भेलै, पूरब ई भेलै। हँ, अच्छा, तऽ अथी लिअ जतिन। हँ, आब एखन जए कीन लै चलि। ओम श्रीधर इहा गच्छ यः तिष्ठ जल घंटी एतान् पाद्यात् अर्घात्मने स्नाने पुनर् आत्मन्या ओम श्रीधराय नमः। फेर लिअ। इदम अर्घम ओम श्रीधराय नमः। फेर लिअ जल। इदम आत्मन्यम ओम श्रीधराय नमः। चानन लऽ लिअ। इदम लेपनम ओम श्रीधराय नमः। ज्योतिर्यते जटिला ओम श्रीधराय नमः। फूल लिअ। एतानि पुष्पाणि ओम श्रीधराय नमः। फेर फूल लिअ। एतानि पुष्पाणि ओम श्रीधराय नमः। फेर फूल लिअ। एतानि पुष्पाणि ओम श्रीधराय नमः। दूध लऽ लिअ। इदम दुर्वादलम ओम श्रीधराय नमः। तुलसी पात में कनि चानन मिला कहलियौ ने, तुलसी पात कनि लगतौ। एतानि सचन्दन तुलसी पत्रम ओम श्रीधराय नमः। बिलपत्र लऽ लिअ। इदम बिलपत्रम ओम श्रीधराय नमः। जल घंटी एतानि पुष्प धूप तांबूल तथा नानाविध नैवेद्यान् ओम श्रीधराय नमः। फेर जल लिअ। इदम आत्मन्यम ओम श्रीधराय नमः। दुनू हाथे फूल लऽ लिअ। एक पुष्पांजलि ओम श्रीधराय नमः। आब दक्षिण में आबि जाउ। लिअ जतिल जतिल जतिल। हँ, ओम मधुसूदन यहाँ गच्छ य तिष्ठ जल घंटी एतान् पाद्यात् अर्घात्मनि स्नाने पुनर् आत्मन्यान् ओम श्रीधराय नमः। फेर लिअ जल। इदम ओम मधुसूदनाय नमः। हाँ, फेर जल लिअ। इदम अर्घम ओम मधुसूदनाय नमः। फेर जल लिअ। इदम आचमन्यम ओम मधुसूदनाय नमः। चानन लऽ लिअ। इदम लेपनम ओम मधुसूदनाय नमः। पुल्यते जपिला। ॐ मधुसूदनाय नमः पुल्य एतानि पुष्पाणि। ॐ मधुसूदनाय नमः एतानि पुष्पाणि। ॐ मधुसूदनाय नमः एतानि पुष्पाणि। ॐ मधुसूदनाय नमः द्विविधं दुर्वादलम्। ॐ मधुसूदनाय नमः बिल्पत्रिदं बिल्पत्रम्। ॐ मधुसूदनाय नमः जल घंटे एतानि गन्धपुष्प धूप तांबूल यथाभाग नानाविध नैवेद्यान्। ॐ मधुसूदनाय नमः फेर जल लिअ इदं आचमनीयम्। ॐ मधुसूदनाय नमः दुनू हाथे फूल लऽ लिअ एक पुष्पांजलि। ॐ मधुसूदनाय नमः दक्षिण पश्चिम कोण में ओम ऋषिकेश यहाँ गच्छ ज्योतिष्ठ जल घंटी एतानि पाद्यात् अर्घात्मनि स्नाने पुनर् आत्मन्यान्। ओम ऋषिकेशाय नमः ऋषिकेशाय नमः ऋषिकेशाय नमः। हाँ जलिदम अर्घम। ओम ऋषिकेशाय नमः जलिदम आत्मन्यम। ओम ऋषिकेशाय नमः जानलयमं। ओम ऋषिकेशाय नमः ज्योतिर्लयते जपिला। ओम ऋषिकेशाय नमः पुल्य एतानि पुष्पाणि। ओम ऋषिकेशाय नमः एतानि पुष्पाणि। ओम ऋषिकेशाय नमः एतानि पुष्पाणि। ओम ऋषिकेशाय नमः द्विगुलयं दुर्वादलम्। ओम ऋषिकेशाय नमः बिल्पत्रयं बिल्पत्रम्। ओम ऋषिकेशाय नमः जल घंटी एतानि गन्धपुष्प धूप दीप तांबूल चनाभाग नानाविध नैवेद्यान्। ओम ऋषिकेशाय नमः आचमनीयम्। ओम ऋषिकेशाय नमः दुनू हाथे फूल लऽ लिअ एक पुष्पांजलि। ओम ऋषिकेशाय नमः आप पश्चिम में लगे बाय। ओम भूर्भुवः स्वः त्रिविक्रम।